यदै सर्वाणि कर्माणि अपलपरतया वर्णितानीति बुद्ध्वा तानि त्वय्यर्पितान्येव हि समनुचरन् यानि नैष्कर्म्यमीश मा भूद्वेदैर्निषिद्धे कुहचिदपि मनः कर्मवाचां प्रवृत्तिः दुर्वर्जं चेदवाप्तं तदपि खलु भवत्यर्पये चित्प्रकाशे यस्त्वन्यः कर्मयोगः तव भजनमयः तत्र चाभीष्टमूर्तिं हृत्यां सत्त्वैकरूपां दृशति हृदि मृदि क्वापि वा भावयित्वा पुष्पैर्गन्धैर्निवेद्यैर् अपि च विरचितैः शक्तितो भक्तिपूतैः नित्यं वर्यां सपर्यां विदधदै विभो त्वत्प्रसादं भजेयम् स्त्रीशूद्राः त्वद्गदादि श्रवणविरहिताः आसतां ते दयार्हाः त्वत्पादासन्नयातान् द्विजकुलजनुषो हन्त शोचाम्यशान्तान् प्रीत्यर्थं ते यजन्तो बहुकथितमपि त्वाम् अनाकर्णयन्तो दृप्ता विद्याभिजात्यैः किमु न विदधते दादृशं मा कृता मां पापोऽयं कृष्णरामेत्यभिलभति निजं गूहितुं दुश्चरित्रं निर्लज्जस्यास्य वाचा बहुतरकथनीयानि मे विघ्नितानि भ्राता मे वन्द्यशीलो भजति किल सदा विष्णुमित्थं बुधांस्ते निन्दन् युच्चैर्हसन्ति त्वयि निहितमतिं दादृशं मा कृता मां स्वेदच्छायं कृते त्वां मुनिवरवपुषं प्रीणयन्ते तपोभिः त्रेतायां सृक्ष्रुवाद्यङ्गितमरुणतरुं यज्ञरूपं यजन्ते सेवन्ते तन्द्रमार्गैः विलसदरिगतं द्वापरे श्यामलाङ्गं नीलं सङ्कीर्तनात्यैः इह कलिसमये मानुषास्त्वां भजन्ते सोऽयं कालेयकालो जयति मुररिपो यत्र सङ्कीर्तनाद्यैः निर्यत्नैरेव मार्गैः अखिलतनचिरात् त्वत्प्रसादं भजन्ते जादास्त्रेधा कृतादौ अपि हि किल कलौ सम्भवं कामयन्ते दैवात् तत्रैव जातान् विषयविषरसैः मा विभो वञ्चयस्मान् भक्तास्तावत् कलौ स्युः द्रमिलभुवि तदो भूरिशस्तत्र चोच्छैः कावेरीं ताम्रपर्णीम् अनुकिलकृतमालाञ्च पुण्यां प्रतीचीं हामामप्येददन्द भवमपि च विभो किञ्चिदञ्जत्रसं त्वयि आशापाशैः निबध्य भ्रमयन भगवन् पूरय त्वन्निषेवां दृष्ट्वा धर्मद्रुहं तं कलिमपकरुणं प्राङ्महीक्षित् हन्तुं व्याकृष्टकट्कोऽपि न विनिहितवान् सारवेदी गुणांशाद् त्वत्सेवाद्याशु सिद्धेत् असदिह न तदा त्वत्परे चैषभीरुः यत्तु प्रागेव रोगादिभिरपहरते तत्र हा शिक्षयैनं गङ्गा गीता च गायत्र्यपि च तुलसिका गोपिका चन्दनं तत् सालग्रामादिपूजा परपुरुष तदैकादशी नामवर्णाः एतान्यष्टाभ्ययत्नान्ययि कलिसमये त्वत्प्रसादप्रवृद्ध्या क्षिप्रं मुक्तिप्रदानीत्यभिददृशयः तेषु मां सज्जयेताः देवर्षीणां पितॄणाम् अभिन पुनरिनि किङ्करो वासभूमन् योऽसौ सर्वात्मना त्वां शरणमुपगतः सर्वकृत्यानि हित्वा
तस्योत्पन्नं विकर्माप्यखिलम् अनुबधस्येव चित्तस्थितस्त्वं तन्मे पापोत्तापान् पवनपुरपते रुन्धि भक्तिं प्रणीयाः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।